ओं शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदं तं भक्तानाम् एकदन्तमुपास्महे वागीसाद्याः सुमनसः सर्वार्धानामुपक्रमे यन्नत्वा कृतकृत्याः स्युः तं नमामि गजाननम् शारदा शारदाम्बोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिः सन्निधिं क्रियात् ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलं गोष्पदीकृतवारासम् असकीकृतराक्षसं रामाय नमः मालारत्नं वन्दे नीलात्मजम् अंजनानन्दनं वीरं जानकीशोकनाशनं कपीशम् अक्षहन्तारं वन्दे लङ्काभयङ्करं मामिषीकृतमार्ताण्डं गोष्पदीकृतसागरम् तृणीकृतदशग्रीवम् आञ्जनेयं नमाम्यहम् उल्लङ्घ्य सिन्धोः सलिलं सलीलं यस्सोकमह्निञ्जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामिदं प्राञ्जलिराञ्जनेयम् आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमणीयविग्रहं पारिजाततरुमूलवाचनं भावयामि पवमाननन्दनं यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि वैदेही सहितं सुरुद्रमतले हैमे महामण्डपे मध्ये पुष्पकमासने मणिमये वीरासने सुस्थितम् अग्रे वाचयति प्रभञ्जनसुते तत्त्वं मुनिभ्यः परं व्याख्यान्तं वरदादिभिः परिवृतं रामं भजे श्यामलं वामे भूमिसुता पुरश्च हनुमान् पश्चात् सुमित्रासुतः शत्रुघ्नो भरतश्च पार्श्वदलयोः वायव्यादिकोणेषु च सुग्रीवश्च विभीषणश्च युवराट् तारासुतो जाम्बवान् मध्ये नीलसरोजकोमलरुचिं रामं भजे श्यामलं माता रामो मत्पिता रामभद्रो भ्राता रामो मत्सखा राघवेशः सर्वस्वं मे रामचन्द्रो दयालुः नान्यं देवं नैव जाने न जाने नमोऽस्तु रामाय सलक्ष्मणाय देव्ये च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रियमानिलेभ्यो नमोऽस्तु चन्द्रार्क मरुद्गणेभ्यः श्रीगुरुभ्यो नमः हरिः ओम् इति प्रतिसमादिष्टो हनुमान् मारुतात्मजः प्रविवेश पुरीं लङ्कां पूज्यमानो निशाचरैः प्रविश्य च महातेजा रावणस्य निवेशनं ददर्श मृजया हीनां सातङ्कामिव रोहिणीं वृक्षमूले निरानन्दां राक्षसीभिः समावृतां निभृतः प्रणतः प्रह्वासोऽभिगम्याभिवाद्य च दृष्ट्वा तम् आगतं देवी हनूमन्तं महाबलं तूष्णीम् आस्ततदा दृष्ट्या स्मृत्वा प्रमुदितादिभवत् सौम्यं दृष्ट्वा मुखं तस्याः हनुमान् प्लवगोत्तमः रामस्य वचनं सर्वम् आख्यातुम् उपचक्रमे वैदेही कुशली रामः सह सुग्रीवलक्ष्मणः विभीषणसहायश्च हरीणां सहितो बलैः कुशलं चाह सिद्धार्थो हतशत्रुररिन्दमः विभीषणसहायेन रामेण हरिभिः सह निहतो रावणो देवी लक्ष्मणस्य नयेन च पृष्ट्वा तु कुशलं रामो वीरस्त्वां रघुनन्दनः अब्रवीत् परमप्रीतः कृतार्थेनान्तरात्मना प्रियम् आख्यामि ते देवी त्वां तु भूयः सभाजये दिष्ट्या जीवसि धर्मज्ञे जयेन मम संयुगे तव प्रभावात् धर्मज्ञे महान् रामेण संयुगे लब्धो वो विजयः सीते स्वस्था भव गतव्यथा रावणश्च हतः शत्रुः लङ्का चेयं वशे स्थिता मया ह्यलब्धनिद्रेण दृढेन तव निर्जये प्रतिज्ञैषा विनिस्तीर्या बद्ध्वा सेतुं महादधौ सम्भ्रमश्च न गन्तव्यो वर्तन्त्या रावणालये विभीषणविधेयं हि लङ्कैश्वर्यमिदं कृतं तदा स्वसिः विश्वस्ता स्वगृहे परिवर्तसे अयं चाभ्येति संहृष्टः त्वद्दर्शनसमुत्सुकः एवमुक्ता समुत्पत्त्या सीता शशिनिभानना प्रहर्षेणावरुद्धा सा व्याजहार न किञ्चन अब्रवीच्च हरिश्रेष्ठः सीताम् अप्रतिजल्पतीं किं
किन्नु चिन्तयसे देवी किन्नु मां नाभिभाषसे एवमुक्ता हनुमता सीता धर्मे व्यवस्थिता अब्रवीत् परमप्रीता हर्षगद्गदया गिरा प्रियम् एतदुपश्रुत्य भर्तुर्विजयसंसृतं प्रहर्षवसमापन्ना निर्वाक्यास्मि क्षणान्तरम् न हि पश्यामि सदृशं चिन्तयन्तीं प्लवङ्गमा मत्प्रियाख्यान कस्येह तव प्रत्यभिनन्दनं न च पश्यामि तत्सौम्या पृथिव्यामपि वानरा सदृशं मत्प्रियाख्याने तव दातुं भवेत् समं हिरण्यं वा सुवर्णं वा रत्नानि विविधानि च राज्यं वा त्रिषु लोकेषु नैतदर्हसि भाषितुम् एवम् उक्तस्तु वैदेह्या प्रत्युवाच प्लवङ्गमः गृहीतप्राञ्जलिर्वाक्यं सीतायाः प्रमुखे स्थितः भर्तुः प्रियहिते युक्ते भर्तुर्विजयकाङ्क्षिणी स्निग्धमेवं विदं वाक्यं त्वमेवार्हसि भाषितुम् तवै तद्वचनं सौम्ये सारवत् स्निग्धमेव च रत्नौघाद्विविधाच्चासि चापि देवराज्याद्विशिष्यते अर्धतश्च मया प्राप्ताः देवराज्यादयो गुणाः हतशत्रुं विजयिनं रामं पश्यामि सुस्थितम् तस्य तद्वचनं श्रुत्वा मैथिली जानकात्मजा ततः सुभतरं वाक्यम् उवाच पवनात्मजम् अतिलक्षणसम्पन्नं माधुर्यगुणभूषितं बुद्ध्याह्यष्टाङ्गया युक्तं त्वमेवार्हसि भाषितुं श्लाघनीयो निलस्य त्वं पुत्रः परमधार्मिकः बलं शौर्यं श्रुतं सत्वं विक्रमो दाक्ष्यमुत्तमं तेजक्षमा धृतिस्थैर्यं विनीतत्वं न संशयः एते चान्ये च बहवो गुणास्त्वय्येव शोभनाः अधोवाच पुनः सीताम् असम्भ्रान्तो विनीतवत् प्रगृहीताञ्जलिर्हर्षात् सीतायाः प्रमुखे स्थितः इमास्तु खलु राक्षस्यो यदि त्वम् अनुमन्यसे हन्तुमिच्छाम्यहं सर्वायाभिस्त्वं तर्जिता पुरा क्लिश्यन्तीं पतिदेवां त्वाम् अशोकवनिकां गतां घोररूपसमाचाराः क्रूराः क्रूरतरे क्षणाः राक्षस्यो दारुणकथा नरमेतत् प्रयच्छ मे मुष्टिभिः पाणिभिः सर्वा चरणैश्चैव शोभने इच्छामि विविधैर्घातैः हन्तुमेता सुदारुणाः घातैर्जानुप्रहारैश्च दशनानां च पातनैः भक्षणैः कर्णनासानां केशानां लुञ्छनैस्तदा नखैः शुष्कमुखीभिश्च धारणैर्लङ्घनैर्हतैः निपात्य हन्तुमिच्छामि तव विप्रियकारिणि एवं प्रकारैर्बहुभिः विप्रकारैर्यशस्विनी हन्तुमिच्छाम्यहं देवी तवेमाह कृतकिल्भिषाः एवम् उक्ता हनुमता वैदेही जनकात्मजा उवाच धर्मसंहितं हनुमन्तं यशस्विनी राजसंश्रय वश्यानां कुर्वन्तीनां पराज्ञया विधेयानां च दासीनां कः कुप्येद्वानरोत्तमा भाग्यवैषम्ययोगेन पुरा दुश्चरितेन च मयेतत् प्राप्यते सर्वं स्वकृतं ह्युपभुज्यते प्राप्तव्यं तु दशायोगात् मयि तदिति निश्चितं दासीनां रावणस्याहं मर्शयामिह दुर्बला आज्ञप्ता रावणेनैत राक्षस्यो माम् अतर्जयन् हते तस्मिन् न कुर्युहि तर्जनं वानरोत्तमा अयं व्याघ्रसमीपे तु पुराणो धर्मसंस्थितः वृक्षेण गीतश्लोके मे तं विबोधप्लवङ्गमा न परः पापमादत्ते परेषां पापकर्मणां समयो रक्षितव्यस्तु सन्तश्चारित्रभूषणाः पापानां वा शुभानां वा वदार्हानां प्लवङ्गमा कार्यं करुणमार्येण न कश्चिन्नापराध्यति लोकहिंसा विहाराणां रक्षसां कामरूपिणीं कुर्वतामपि पापानि नैव कार्यम् अशोभनम् एवम् उक्तस्तु हनुमान् सीतया वाक्यकोविदः प्रत्युवाच ततः सीतां रामपत्नीं यशस्विनीं युक्ता रामस्य भवति धर्मपत्नी यशस्विनी
प्रतिसन्दिह मां देवी गमिष्ये यत्र राघवः एवमुक्ता हनुमता वैदेही जनकात्मजा अब्रवीत् द्रष्टुमिच्छामि भर्तारं वानरोत्तम तस्या तद्वचनं श्रुत्वा हनुमान् मारुतात्मजः हर्षयन् मैथिलीं वाक्यम् उवाचेदं महाद्युतिः पूर्णचन्द्राननं रामं द्रक्ष्यस्यार्ये सलक्ष्मणं स्थितमित्रं हतामित्रं सचीव त्रदशेश्वरं तामेव मुक्त्वा राजन्तीं सीतां साक्षादिव श्रियम् आजगाम महावेगो हनुमान् यत्र राघवः। इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 16उत्तरशततमः सर्गः। एतत्फलं रामचन्द्रार्पणमस्तु। स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महिं महिषाः। ओ ब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु। काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी। देशोऽयं क्षोभरहितो ब्राह्मणाः सन्तु निर्भयाः। अपुत्राः पुत्रिणः सन्तु पौत्रिणः। अधनाः सदनाः सन्तु जीवन्तु शरदां शतं। चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं प्रोक्तं महापातकनाशनं। शृण्वन् रामायणं भक्त्या यः पादं पदमेव वा स याति ब्रह्मणस्थानं ब्रह्मणा पूज्यते सदा। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। मङ्गलं कौसलेन्द्राय महनीयगुणाब्धये चक्रवर्तितनूजाय सार्वभौमाय मङ्गलं। वेदान्तवेद्याय मेघश्यामलमूर्तये पुंसां मोहनरूपाय पुण्यश्लोकाय मङ्गलं। विश्वामित्रान्तरङ्गाय मिथिलानगरीपतेः भाग्यानां परिपाकाय भव्यरूपाय मङ्गलं। पितृभक्ताय सततं भ्रातृभिः सह सीतया नन्दिताखिललोकाय रामभद्राय मङ्गलं। त्यक्तसाकेतवासाय चित्रकूटविहारिणे सेव्याय सर्वयमिनां धीरोदाराय मङ्गलं। सौमित्रिणा च जानक्या चापबाणासिधारिणे संसेव्या सदा भक्त्या स्वामिने मङ्गलं। दण्डकारण्यवासाय खण्डितामरशत्रवे रुद्रराजाय भक्ताय मुक्तिदायास्तु मङ्गलं। सादरं सपरीदत्तफलमूलाभिलाषणे सौलभ्यपरिपूर्णाय सत्त्वोद्धृक्ताय मङ्गलं। हनुमत्समवेताय हरीशाभीष्टदायिने वालिप्रमदनायास्तु महाधीराय मङ्गलं। श्रीमते रघुवीराय सेतुल्लङ्घितसिन्धवे चतुराक्षसराजाय रणधीराय मङ्गलम्। आसाद्य नगरीं दिव्यामभिषिक्ताय सीतया राजाधिराजराजाय रामभद्राय मङ्गलम्। मङ्गलाशासनपरैः मदाचार्यपुरोगमैः सर्वैश्च पूर्वैराचार्यैः सत्कृतायास्तु मङ्गलम्। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यज्जत्सकलं परस्मै नारायणाय समर्पयामि। यदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव श्रीराघव नमोऽस्तु ते। आत्मा त्वं क्षितिजामतिः प्राणाः शरीरं गृहं पूजा ते विषयोपभोगरचना निद्रा समाधिस्थितिः सञ्चारः पदयो प्रदक्षिणविधिस्तोत्राणि सर्वा गिरो यद्यत्कर्म करोमि तत्तदखिलं रामास्तु ते पूजनम्। एतत्फलं रामचन्द्रार्पणमस्तु। सर्वे जना सुखिनो भवन्तु, సమస్త సన్మంగళాని భవంతు। మన ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి। హరి ఓం।